ॐ श्रीगणेशाय नमः। अथ श्री बुधस्तोत्रम् विनियोगः। ॐ अस्य श्री बुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः, अनुष्टुप् छन्दः, बुधो देवता, बुधदेव प्रीत्यर्थे जपे पाठे विनियोगः। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं। भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा। यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा। यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा। यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशु सिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतां सौम्यं सौम्यगुणान्वितां सोमसूनुं सुराराध्यां सर्वदां सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आसितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनूभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। श्रीबुधदेवार्पणमस्तु।